जन्म औषधि मंत्र तपः समाधिजाः सिद्धयः जन्म औषधि मंत्र तपः समाधिजाः सिद्धयः जात्यंतर परिणामः प्रकृत्यापुरात् जात्यंतर परिणामः प्रकृत्यापुरात् निमित्तमप्रयोजकं प्रकृतीनां वर्णभेदस्तु ततः क्षेत्रिकवत् निमित्तमप्रयोजकं प्रकृतीनां वर्णभेदस्तु ततः क्षेत्रिकवत् निर्माणचित्तानि अस्मितामात्रात् निर्माणचित्तानि अस्मितामात्रात् प्रवृत्तिभेदे प्रयोजकं चित्तमेकमनेकेषां प्रवृत्तिभेदे प्रयोजकं चित्तमेकमनेकेषां तत्र ध्यानजं अनाशयम् तत्र ध्यानजं अनाशयम् कर्माशुक्लाकृष्णं योगिनः त्रिविधमितरेषाम् कर्माशुक्लाकृष्णं योगिनः त्रिविधमितरेषाम् ततः तद्विपाकानुगुणानामेव अभिव्यक्तिः वासनानाम् ततः तद्विपाकानुगुणानामेव अभिव्यक्तिः वासनानाम् जाति देश काल व्यवहितानामपि आनन्तर्यं स्मृति संस्कारयोः एकरूपत्वात् जाति देश काल व्यवहितानामपि आनन्तर्यं स्मृति संस्कारयोः एकरूपत्वात् तासाम् अनादित्वं चाशिषो नित्यत्वात् तासाम् अनादित्वं चाशिषो नित्यत्वात् हेतु फल आश्रय आलम्बनैः सङ्गृहीतत्वात् एषामभावे तदभावः हेतु फल आश्रय आलम्बनैः सङ्गृहीतत्वात् एषामभावे तदभावः अतीतानागतं स्वरूपतः अस्ति अध्वभेदाद्धर्माणाम् अतीतानागतं स्वरूपतः अस्ति अध्वभेदाद्धर्माणाम् ते व्यक्तसूक्ष्मा गुणात्मानः ते व्यक्तसूक्ष्मा गुणात्मानः
परिणामैकत्वात् वस्तुतत्त्वम् परिणामैकत्वात् वस्तुतत्त्वम् वस्तुसाम्ये चित्तभेदात् तयोर्विभक्तपन्थाः वस्तुसाम्ये चित्तभेदात् तयोर्विभक्तपन्थाः न चैकचित्ततन्त्रं चेत् वस्तु तदप्रमाणकम् तदा किं स्यात् न चैकचित्ततन्त्रं चेत् वस्तु तदप्रमाणकम् तदा किं स्यात् तदुपरागापेक्षित्वात् चित्तस्य वस्तुज्ञाताज्ञातम् तदुपरागापेक्षित्वात् चित्तस्य वस्तुज्ञाताज्ञातम् सदा ज्ञाताश्चित्तवृत्तयः तत्प्रभो पुरुषस्य अपरिणामित्वात् सदा ज्ञाताश्चित्तवृत्तयः तत्प्रभो पुरुषस्य अपरिणामित्वात् न तत्स्वाभासं दृश्यत्वात् न तत्स्वाभासं दृश्यत्वात् एकसमये च उभयानवधारणम् एकसमये च उभयानवधारणम् चित्तान्तरदृश्ये बुद्धिबुद्धेः अतिप्रसङ्गः स्मृतिसङ्करश्च चित्तान्तरदृश्ये बुद्धिबुद्धेः अतिप्रसङ्गः स्मृतिसङ्करश्च चितेः अप्रतिसङ्क्रमायाः तदाकारापत्तौ स्वबुद्धिसंवेदनम् चितेः अप्रतिसङ्क्रमायाः तदाकारापत्तौ स्वबुद्धिसंवेदनम् द्रष्टृदृश्योपरक्तम् चित्तम् सर्वार्थम् द्रष्टृदृश्योपरक्तम् चित्तम् सर्वार्थम् तदसङ्ख्येयवासनाभिश्चित्रमपि परार्थम् संहत्यकारित्वात् तदसङ्ख्येयवासनाभिश्चित्रमपि परार्थम् संहत्यकारित्वात् विशेषदर्शिनः आत्मभावभावनानिवृत्तिः विशेषदर्शिनः आत्मभावभावनानिवृत्तिः तदा विवेकनिम्नम् कैवल्यप्राग्भारन् चित्तम् तदा विवेकनिम्नम् कैवल्यप्राग्भारन् चित्तम् तच्छिद्रेषु प्रत्ययान्तराणि संस्कारेभ्यः तच्छिद्रेषु प्रत्ययान्तराणि संस्कारेभ्यः हानमेषाम्
क्लेशवदुक्तं हानमेषां क्लेशवदुक्तं प्रसंख्याने प्यकुसीदस्य सर्वथा विवेकख्यातेः धर्ममेघसमाधिः प्रसंख्याने प्यकुसीदस्य सर्वथा विवेकख्यातेः धर्ममेघसमाधिः ततः क्लेशकर्मनिवृत्तिः ततः क्लेशकर्मनिवृत्तिः तदा सर्वावरणमलापेतस्य ज्ञानस्य आनन्त्यात् ज्ञेयमल्पम् तदा सर्वावरणमलापेतस्य ज्ञानस्य आनन्त्यात् ज्ञेयमल्पम् ततः कृतार्थानां परिणामक्रमसमाप्त्यनुगुणानां ततः कृतार्थानां परिणामक्रमसमाप्त्यनुगुणानां क्षणप्रतियोगी परिणामापरान्त निर्ग्राह्य क्रमः क्षणप्रतियोगी परिणामापरान्त निर्ग्राह्य क्रमः पुरुषार्थशून्यानां गुणानां प्रतिप्रसवः कैवल्यं स्वरूपप्रतिष्ठा वा चितिशक्तिरिति पुरुषार्थशून्यानां गुणानां प्रतिप्रसवः कैवल्यं स्वरूपप्रतिष्ठा वा चितिशक्तिरिति इति कैवल्यपादश्चतुर्थः इति पातञ्जल योगसूत्रः समाप्तिः सहनोभवतु सहनौ भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै ॐ शान्ति शान्ति शान्तिः